ओम ओम अभ्यसंबूध पृथिवीरसाष्टा विश्वकर्मण समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषसविसमाजानमग्रे वेदागमेदं गुरुडं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वानमृत इह भवति नान्यपन्था विद्यते गणाया प्रजापतिश्चरति गर्भे अन्तः अजायमानो भवता विदागते तस्य धीराः परिजानन्ति योनिं परीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः ममोर्जाय ब्राह्मजे ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रवन् यस्तेवं ब्राह्मणो विद्यात् तस्य देवा असन्दते प्रेष्ठते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनुष्याणाम् अमुं मनुष्याणां सर्वं मनुष्याणाम्. இது ஒரு அனுவாகம்.